मणिना वलयं वलयेन मणिः मणिना वलयेन विभाति करः। कविना च विभु विभुना च कविः कविना विभुना च विभाति सभा। वार्तावल्याः एतस्यां प्रस्तुतिसभायां शोभमानाः भवन्तः दर्शकाः। कार्यक्रमस्य एतस्मिन् नूतने अङ्के भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरन् अयमहं संस्कृतप्रवाचकः गवीश द्विवेदी नमस्करोमि। अत्र उपस्थितः अहं नीतीश भारद्वाजः अपि सभायां स्वस्वस्थानेभ्यः सम्पृक्तान् सुहृदः दर्शकान् संस्कृतसेवकान् च अभिवादये। अभिवादनं स्वागतं वा अस्माकं कश्चन संस्कारः अस्ति। आम्, मनुस्मृत उक्तमपि अस्ति अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। सत्यम्। एतादृशाः एव विविधशिक्षाः भारतीयज्ञानग्रन्थेषु वर्णिताः सन्ति। अमूल्याः एताः शिक्षाः सुभाषितरूपेण अपि अभिज्ञायन्ते। आयान्तु एतादृशेषु एव व्यवहारबोधकेषु सुभाषितेषु एकं सुभाषितम् अवलोकयामः अस्माकं केन्द्रजप्रभागे। यः पठति लिखति पश्यति परिपृच्छति पंडितानुपाश्रयति तस्य दिवाकरकिरणैः नलनीदलमिव विस्तारिता बुद्धिः। जो पढ़ता है, लिखता है, ध्यान से देखता है, प्रश्न पूछकर अपने मन की आशंकाओं को दूर करता है, बुद्धिमानों का आश्रय लेता है, उसकी बुद्धि सूरज की किरणों से विकसित होने वाले कमल दल की तरह विकसित होती है। Intellect of a person who reads, writes, observes closely, inquires to clear his own doubts, lives in the company of wise and learned persons is intensified, just as the lotus petals expand by the rays of the sun. सुभाषितस्य अनन्तरम् अधुना केन्द्रजप्रभागे एव पश्यामः प्रवाहि वार्ताः। एतस्मिन् च पर्याये विशेषरूपेण संस्कृतसप्ताहाचरणपराः वार्ताः अस्माभिः सन्ति सङ्कलिताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः पोलेण्ड् यूक्रेन देशयोः यात्रा सफलतया अनुष्ठिता जाता। पोलेण्ड् देशे प्रधानमन्त्रिणे मोदिने सस्वागतं विशेषसम्माननमपि प्रदत्तं गतम्। अपरत्र यूक्रेन देशस्य राष्ट्रपतिं च सम्मिल्य तेन द्विपक्षस्तरीय सहयोगसंवर्धनार्थम् अथ अन्ताराष्ट्रियविधीनां सहयोगपरानुपालनार्थमपि प्रतिबद्धता प्रकटिता। देशे ऑगस्ट मासस्य 23 दिनाङ्के प्रथमराष्ट्रियान्तरिक्षदिवसः अनुष्ठितं गतः। चन्द्रं संस्पृशन् जीवनस्य संस्पर्शः इत्येतद्ध्येयमात्रम् अवलम्ब्य आयोजिते कार्यक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः नवदिल्लीस्थ भारतमण्डपे उपस्थिता जाता। अथ प्रधानमन्त्री नरेन्द्र मोदी अपि प्रथमराष्ट्रियान्तरिक्षदिवसावसरे सर्वान् देशवासिनः वर्धापितवान्। रक्षामन्त्री राजनाथ सिंहः वाशिंग्टन नगरे संयुक्तराज्यामेरिकीयं स्वसमकक्षं लॉयड ऑस्टिन इत्येतं सम्मिल्य द्विपक्षस्तरीयां महत्त्वपूर्णां मन्त्रणां कृतवान्। नेतृद्वयेन तावत् रक्षोद्योगक्षेत्रीय सुरक्षादिषु विषयेषु सहयोगाय अथ अन्ताराष्ट्रियप्रकरणेषु अपि व्यापकचर्चा कृता। वक्फ बोर्ड इत्येतेन सम्बद्धम् ऐषमः संशोधनविधेयकम् आधृत्य घटितायाः संयुक्तसंसदीयसमितेः प्रथमम् उपवेशनं संसद् भवन परिसरे अभवत्। राज्यवर्तिनां वक्फ बोर्ड इत्येतेषाम् अधिकारान् समीक्षितुं वक्फ इत्येतेन सम्बद्धानां सम्पत्तीनां पञ्जीकरण सर्वेक्षणार्थं सम्बद्धातिक्रमणं दूरीकर्तुं च समाधानमात्राय यतते एषा संयुक्तसंसदीया समितिः। श्रावण पूर्णिमा माहात्म्यमूलस्य श्रावणोपाकर्मानुष्ठानस्य यथाविधि समायोजनं वाराणसीस्थस्य सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य आचार्यैः शोधछात्रादिभिः च विहितम्। अवधेयास्पदं यत् एतदेव आलक्ष्य संस्कृतदिवसायोजनं सर्वत्र जायते। देशं समेत्य विदेशेषु अपि सभारतगौरवं संस्कृताजागृतेः सर्वतः दृष्टिपथे समायाता। संस्कृत दिवसम् अथ एतद्दिनानुगुणं संस्कृत सप्ताहं च आलक्ष्य सर्वत्र सर्वं संस्कृतमयम् इव प्रतिभातम्। अधिभारतं संस्कृत विश्वविद्यालयेषु संस्कृतपराणि चर्चासत्रादीनि बहूनि समायोजितानि जातानि। अधिभारतं संस्कृत विश्वविद्यालयान् समेत्य महाविद्यालयादिषु अपि संस्कृतमयाः अनेके कार्यक्रमविशेषाः समायोजिताः दृष्टिङ्गताः। देशस्य अनेकेषु भागेषु विशेषतः सुदूरवर्ति क्षेत्रेषु अपि संस्कृतप्रसारः अभिलक्षितः जातः।
संस्कृताधाररूपेषु देशस्य अनेकेषु विद्यालयेषु अपि छात्राः संस्कृतपरं विविधाचरणं विहितवन्तः। संस्कृतभविष्यरूपाः छात्राः एते श्लोकोच्चारणगीतादिकार्यक्रमेषु सोत्साहं सहभागितां विहितवन्तः। त्रिभिः केन्द्रीय संस्कृत विश्वविद्यालयैः सम्मिल्य ऑगस्ट मासस्य 22 दिनाङ्कतः 23 दिनाङ्कं यावत् AICTE इत्यस्य परिसरे द्विदिवसीयः उत्कर्षमहोत्सवः आयोजितं गतः। अत्र महोत्सवे विदुषां समुपस्थित्यां विमर्शात्मकानि विशिष्टसत्राणि अनुष्ठितानि। अत्र सांस्कृतिककार्यक्रमेषु नवग्रहान् समाश्रित्य अनुष्ठिता नृत्यप्रस्तुतिः अपि विशिष्टा आलक्षिता। संस्कृत सप्ताहावसरे विश्वस्मिन् विविध कार्यक्रमाः जाताः इति अवलोक्य भवन्तः अपि प्रसन्नाः स्युः। अत्रैव संस्कृतप्रेमिभ्यः संस्कृताध्येतृभ्यः च अस्ति इतोपि कश्चन प्रसन्नताविषयः, यतः अनतिचिरमेव लोकार्पितं गतः विशिष्टः भारतीयज्ञानपरम्परा पोषकः शब्दकोशः, नवखण्डात्मकः आङ्ग्लसंस्कृतशब्दकोशः एषः निश्चयेन लोकोपकारकं सिद्ध्येत। आयान्तु अवलोकयामः एतदाधारितमेव वृत्तम् अत्र। भावानां सम्यक् सम्प्रेषणाय सम्यक् अभिव्यक्तिः आवश्यकी। सम्यक् अभिव्यक्त्यर्थं सम्यक् शब्दानां चयनम् आवश्यकम्। सम्यक् शब्दानां चयनार्थं च शब्दानां संकलनं भवति आवश्यकम्। अथ शब्दानां संकलनमेव कथ्यते शब्दकोशः। शब्दकोशे शब्दानां वर्तनी, तेषां व्युत्पत्तिः, व्याकरणनिर्देशाः, अर्थाः, परिभाषा, प्रयोगपदार्थाः च भवन्ति। भारतदेशः ज्ञानविज्ञानक्षेत्रे सर्वदैव सम्पूर्णविश्वे च अग्रत्वं भजते। वैदिकसाहित्यरूपेण ज्ञानादित्यस्य उदयः अपि भारते एव अभूत्। इतः एव एतस्य ज्ञानप्रकाशः सम्पूर्णवसुधायां प्रसृतः सञ्जातः। नातिचिरमेव भारतीयविद्याभवनस्य दिल्लीकेन्द्रेण आचार्य रघुवीरविहितस्य आङ्ग्लसंस्कृतशब्दकोशस्य विमोचनं विहितम्। शब्दकोशः अयं 47-अधिक-1900 आचार्य रघुवीरः निर्मितवान् आसीत्। आचार्य रघुवीरः महान् भाषाशास्त्री, राष्ट्रवादी, संस्कृतवेत्ता च आसीत्। भारतीयभाषाः अधिकृत्य तदीयम् अद्वितीयं मौलिकं च योगदानमस्ति। 24-2000 वर्षे भारतीयविद्याभवनस्य KM मुन्शी भारतीयप्राच्यविद्याकेन्द्रेण नवखण्डेषु प्रकाशितस्य एतस्य आङ्ग्लसंस्कृतशब्दकोशस्य विमोचनं स्वयं भारतस्य उपराष्ट्रपतिः जगदीप धनखडः कृतवान्। संस्कृतभाषायाः माहात्म्यविषये उपराष्ट्रपतिः उक्तवान् यत् भारतीयभाषासु संस्कृतं सर्वासां भाषाणां जननी अस्ति। Sanskrit holds a deep connection to the cultural and historical identity of India. As a matter of fact, identity of India is reflected in Sanskrit. Our most cherished texts, the Vedas, the Upanishads, and the epics of Mahabharata and Ramayana were written in this language. It is the language of great sages and seers whose philosophical discourses continue to enlighten the world. Sanskrit is widely recognized as the mother of many modern Indian languages. The vocabulary and linguistic structures of Hindi, Marathi, Bengali, and other languages have borrowed heavily from Sanskrit, which is thus a foundational pillar. 8 वर्षाणां भाषा सम्बद्ध रिक्तस्य समाश्रयेण सह एतस्मिन् शब्दकोशे ऋग्वेदात् 18 शताब्दीं यावत् संस्कृतवाङ्मये प्रयुक्तानां शब्दानां संकलनमस्ति। अस्य शब्दकोशस्य सम्पादनं डॉक्टर लोकेश चन्द्रेण, प्रोफेसर शशिबाला वर्यया च कृतम्। एषः शब्दकोशः विद्यमानान् सर्वानपि आङ्ग्लसंस्कृतशब्दकोशान् अतिक्रमयिष्यति। एषः हि शब्दकोशानां वर्गीकरणस्य, नवीनतमपद्धतीनां, तार्किकसिद्धान्तानां संक्षिप्ततायाः, सुव्यवस्थिततायाः च अनुपालनं करोति। नूतनः अयम् आङ्ग्लसंस्कृतकोशः
प्रत्येकाङ्ग्लशब्दार्थं परिलक्षितानां संस्कृतशब्दानां प्राचुर्येण प्रयोगपुरस्सरं सम्पूर्णं विश्वं मन्त्रमुग्धं करिष्यति। वैज्ञानिकाः विशेषज्ञाः च नूतनानां शब्दानाम् आविष्करणे समर्थाः भविष्यन्ति इति निश्चयेन अस्ति सिद्धमेव।